नमस्सर्वेभ्यः सुसायं च। अथ UGC नेट JRF परीक्षायां 73 कोडसङ्ख्यायाः छात्राणां कृते संस्कृतमाध्यमेन पाठयामि। आदौ वेदसम्बद्धविषयाः सन्ति। तत्र वेदानां सामान्यपरिचयं कुर्मः। वेदाः कति सन्ति? ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः च सन्ति। तत्र ऋग्वेदस्य आचार्यः अस्ति होता। ऋग्वेदसंहितायाम् 28,100 सूक्तानि सन्ति। तानि च 5 शाखासु वर्तन्ते। काः काः? शाकल, दृश्यते? शाकल, बाष्कल, आश्वलायन, शाङ्खायन, माण्डूकेय। तत्र शाकलशाखायां ऋग्वेदप्रातिशाख्यं वर्तते। ऋग्वेदप्रातिशाख्यस्य आचार्यः अस्ति शौनकाचार्यः। स्पष्टं? पुनः ऋग्वेदसंहिता द्विधा विभक्तुं शक्यते। मण्डलरूपेण, अष्टकरूपेण च। 10 मण्डलानि सन्ति। तत्र मण्डलरूपेण, मण्डलक्रमानुसारम् एव 28,100 सूक्तानि सन्ति। तर्हि अष्टकानुसारेण 8 अष्टकाः सन्ति। 8 अष्टकाः सन्ति। पुनः तत्र 64 अध्यायाः सन्ति। पुनः 6,200 वर्गाः सन्ति। पुनः तत्र 10,000 मन्त्राः च सन्ति। स्पष्टं? पुनः ऋग्वेदसंहितस्य ब्राह्मणविषये पठामः। ऐतरेयब्राह्मणः, कौशीतकीब्राह्मणः। कौशीतकीब्राह्मणस्य अपरनाम अस्ति शाङ्कायनब्राह्मणः। कौशीतकीब्राह्मणः, शाङ्कायनब्राह्मणः वा। तत्र ऐतरेयब्राह्मणे 40 अध्यायाः सन्ति। कौशीतकी उत शाङ्खायनब्राह्मणे 30 अध्यायाः सन्ति। पुनः किमस्ति? ऐतरेयब्राह्मणे आश्वलायनकल्पसूत्रम् ऐतरेयब्राह्मणे अस्ति। कल्पसूत्रं पुनः चतुर्था विभक्तुं शक्यते। श्रौतसूत्रं, गृह्यसूत्रं, धर्मसूत्रं, शुल्बसूत्रं चेति। तत्र आश्वलायनकल्पसूत्रे श्रौतसूत्रं, गृह्यसूत्रं च वर्तते।
वर्तेते। पुनः कौशीतकी ब्राह्मणम् उत शाङ्खायन ब्राह्मणे कल्पसूत्रद्वयं वर्तते। शाङ्खायन कल्पसूत्रं पुनः शाम्भव्यगृह्यसूत्रं। तत्र शाङ्खायनकल्पसूत्रे श्रौतसूत्रं गृह्यसूत्रं च वर्तते। शाम्भव्यगृह्यसूत्रे केवलं गृह्यसूत्रमेव वर्तते। पुनः किमस्ति? ऋग्वेदस्य आरण्यकम्। ऋग्वेदस्य आरण्यकद्वयं वर्तते। ऐतरेयारण्यकं, कौशीतकी आरण्यकम्। तत्र ऐतरेयारण्यके 18 अध्यायाः सन्ति। कौशीतकी आरण्यके 15 अध्यायाः सन्ति। ऐतरेयारण्यकम् ऐतरेयब्राह्मणे अन्तर्भवति। कौशीतकी आरण्यकं कौशीतकी ब्राह्मणे उत शाङ्खायन ब्राह्मणे अन्तर्भवति। स्पष्टम्। पुनः ऋग्वेदस्य उपनिषत्, ऐतरेयोपनिषत्, कौशीतकी उपनिषत्। एवमस्ति ऋग्वेदस्य सामान्यपरिचयः। पुनः एकोऽपि विषयः अस्ति, अस्य कालनिर्णयः। संहिता, ऋग्वेदसंहिता एव प्राचीन लब्धेषु प्राचीनग्रन्थः वर्तते। तर्हि तस्य कालः कः इति विषये महती चर्चा प्रचलति। तत्र भारतीयपण्डितानां मते लोकमान्यतिलक् इत्यादीनां भारतीयपण्डितानां मते 300 क्रिस्तोः पूर्वं 300 वर्षात् पूर्वमेव 300 वर्षेभ्यः पूर्वमेव ऋग्वेदसंहितायाः कालः भवति। किन्तु पाश्चात्य वैदेशिकपण्डिताः ये सन्ति, मैक्डोनल्ड् इत्यादीनां वैदेशिकपण्डितानां मते केवलं 1500 वर्षेभ्यः पूर्वमेव ऋग्वेदसंहितायाः कालः भवति। एवं ऋग्वेदसम्बद्ध सामान्यविषयाः समाप्ताः। इदानीं सामवेदसम्बद्धविषयाः पठामः। सामवेदस्य आचार्यः अस्ति उद्गाता। सामवेदे 49,500 सूक्तानि सन्ति। तेषु कति 474,100 सूक्तानि ऋग्वेदस्य मुख्यतया 8-9 मण्डलयोः स्वीकृताः वर्तन्ते। अर्थात् सामवेदस्य केवलं 75 सूक्तानि एव सामवेदे नूतनानि सन्ति। अन्यानि सर्वाणि सूक्तानि ऋग्वेदात् स्वीकृतं वर्तन्ते। स्पष्टम्। तत्र सामवेदः द्विधा विभज्यते, पूर्वार्चिकम् उत्तरार्चिकं चेति। पुनः सामवेदस्य प्रातिशाख्याः सन्ति।
सामवेदप्रातिशाख्यं पुष्पसूत्रं पञ्चविधसूत्रं चेति। सामवेदसंहिता, सामवेदसंहितायां सहस्रशाखाः सन्ति, किन्तु तेषु क्षम्यतां तासु केवलं तिस्रः एव इदानीं लभ्यन्ते। काः? राणायनीयशाखा, राणायनीयशाखा सम्पूर्णतया लभ्यन्ते। कौतुमशाखा, कौतुमशाखायाः केवलं सप्तमप्रपाठक एव लभ्यते। पुनः जैमिनीयशाखा उत तलवकारशाखा सम्पूर्णतया लभ्यते। राणायनीयशाखा सम्बद्ध कल्पसूत्रं वर्तते द्राह्यायणसूत्रं। द्राह्यायणसूत्रं श्रौतसूत्रं, केवलं श्रौतसूत्रं वर्तते। पुनः जैमिनीय उत तलवकार शाखा सम्बद्ध कल्पसूत्राणि वर्तते जैमिनीय श्रौतसूत्रम् उत तलवकार श्रौतसूत्रं, श्रौतसूत्र एव। पुनः किमस्ति? जैमिनीय गृह्यसूत्रम् उत तलवकार गृह्यसूत्रं। पुनः इतोपि एकं वर्तते सामवेदसम्बद्ध कल्पसूत्रं, तद् राणायनीय जैमिनीय द्वयमपि सम्बद्ध कल्पसूत्रं वर्तते। किं? गोभिलगृह्यसूत्रम्। तत्र राणायनीयशाखासम्बद्ध श्रौतसूत्रमस्ति ग्राह्यायण श्रौतसूत्रं। पुनः जैमिनीय शाखासम्बद्ध जैमिनीय श्रौतसूत्रम् उत तलवकार श्रौतसूत्रं। पुनः जैमिनीय शाखासम्बद्ध जैमिनीय उत तलवकार गृह्यसूत्रं वर्तते। इतोपि एकं गृह्यसूत्रं वर्तते गोभिलगृह्यसूत्रं, तद् राणायनीय जैमिनीय द्वयोः सम्बद्ध गृह्यसूत्रं वर्तते। स्पष्टम्? पुनः ब्राह्मण, सामवेदस्य ब्राह्मणग्रन्थाः जैमिनीय ब्राह्मण उत तलवकार ब्राह्मण, पञ्चविंश ब्राह्मण। पञ्चविंश ब्राह्मणस्य अपरनाम वर्तते ताण्ड्यब्राह्मण उत प्रौढब्राह्मण। इतोपि छान्दोग्यब्राह्मण, छान्दोग्यब्राह्मण सामवेदस्य ब्राह्मणं वर्तते। तत्र जैमिनीय उत तलवकार शाखायां जैमिनीय ब्राह्मणम् अन्तर्भवति। पञ्चविंश ब्राह्मण सम्बद्ध पञ्चविंश उत ताण्ड्यब्राह्मण उत प्रौढब्राह्मण सम्बद्ध कल्पसूत्रद्वयं वर्तते मशककल्पसूत्रम् उत आर्षेयकल्पं। पश्यतु, मशककल्पसूत्रम् उत आर्षेयकल्पं श्रौतसूत्रं वर्तते। इतोपि एकं लाठ्यायन श्रौतसूत्रं, तदपि श्रौतसूत्रं वर्तते।
ताण्ड्यशाखायामेव छान्दोग्यब्राह्मणम् अन्तर्भवति। स्मरणीयम्। इतोपि सामवेदस्य आरण्यकस्य नाम किम्? उपनिषद् ब्राह्मणम्। उपनिषद् ब्राह्मणम् इति पश्यति चेत् अस्माकं मनसि तद् ब्राह्मणग्रन्थस्य नाम अस्ति इति एका धारणा, चिन्ता आगच्छति। किन्तु स्मरणीयम्, आरण्यकं वर्तते उपनिषद् ब्राह्मणम्। कस्य आरण्यकं? सामवेदस्य आरण्यकम्। उपनिषद् ब्राह्मणं जैमिनीयशाखा उत तलवकारशाखायाम् अन्तर्भवति। इतोपि छान्दोग्यब्राह्मणस्य प्रथम अध्याये आरण्यकं वर्तते, छान्दोग्यारण्यकम्। छान्दोग्यब्राह्मणं कस्याः शाखायाः आसीत्? ताण्ड्यशाखायाः। अतः ताण्ड्यशाखायाः आरण्यकं वर्तते छान्दोग्यारण्यकं। तद् छान्दोग्यब्राह्मणस्य प्रथम अध्याये अस्ति। इतोपि सामवेदस्य उपनिषद्द्वयमस्ति। केनोपनिषत्, छान्दोग्योपनिषत्। तत्र केनोपनिषत् तलवकारब्राह्मणस्य अन्ते वर्तते। छान्दोग्योपनिषत् छान्दोग्यब्राह्मणस्य अन्ते वर्तते। तर्हि सामवेदस्य उपनिषद्द्वयमस्ति, केनोपनिषत्, छान्दोग्योपनिषत्। ऋग्वेदस्य उपनिषद्द्वयम् अस्ति, ऐतरेयोपनिषत्, कौशितकीयोपनिषत्। स्पष्टम्। इतोपि यजुर्वेदस्य पठामः। यजुर्वेदस्य संहिता। यजुर्वेदः आदौ द्विधा विभज्यते, कृष्णयजुर्वेदः, शुक्लयजुर्वेदः चेति। तत्र यजुर्वेदस्य आचार्यः कः? अध्वर्यु। यजुर्वेदे गद्यं पद्यं च वर्तते। पद्यं गद्यं च वर्तते। सामवेदं सामवेदे ऋग्वेदे च पद्यमेव संहितायां वर्तते, किन्तु यजुर्वेदे गद्यं पद्यं च वर्तते। तत्र द्विधा विभज्यते यजुर्वेदः, कृष्णयजुर्वेदः, शुक्लयजुर्वेदः चेति। कृष्णयजुर्वेदस्य संहिताः वर्तन्ते। पश्यतु, काडकसंहिता, मैत्रायणी संहिता। मैत्रायणी संहितस्य अपरनाम वर्तते कालापसंहिता। पुनः किमस्ति? कपिष्टलकठसंहिता। तत्र काडकसंहिता, कपिष्टलकठसंहिता, मैत्रायणी संहिता, एते संहिताः चरकशाखायां वर्तते। पुनः मैत्रायणी संहिता उत कालापसंहिता सम्बद्ध श्रौतसूत्रमस्ति, मानवश्रौतसूत्रम्। इतोपि एका संहिता अस्ति, तैत्तिरीयसंहिता। तैत्तिरीयसंहिता बहु प्रसिद्धा खलु। कृष्णयजुर्वेदसंहिता वर्तते तैत्तिरीयसंहिता। तैत्तिरीयसंहितायां सप्तकाण्डाः वर्तन्ते। सप्तकाण्डेषु
चतुश्चत्वारिंशत् पाठाः वर्तन्ते। तैत्तिरीयसंहिता द्विधा विभज्यते आपस्तम्भ हिरण्यकेशिं चेति। तत्र तैत्तिरीयसंहितायाः सम्बद्ध तैत्तिरीयप्रातिशाख्यं तस्य कर्ता कः इति न ज्ञायते। पुनः कल्पसूत्राणि कानि? आपस्तम्भकल्पसूत्रं तत्र श्रौतगृह्यधर्मशुल्बसूत्राणि सर्वाणि वर्तन्ते। बोधायनकल्पसूत्रे अपि श्रौतगृह्यधर्मशुल्बसूत्राणि वर्तन्ते। पुनः हिरण्यकेशिन् तस्य कल्पसूत्रे श्रौतगृह्यधर्मसूत्राणि वर्तन्ते, शुल्बसूत्रं न वर्तते। वैखानसश्रौतसूत्रं नाम्येव वर्तते, नाम्नि एव श्रौतसूत्रं वर्तते, वैखानसश्रौतसूत्रं। पुनः कृष्णयजुर्वेदस्य ब्राह्मणग्रन्थद्वयं वर्तते। तैत्तिरीयब्राह्मणं तत्र ऋग्वेदसंहितायां 7 ग्रन्थाः संहितायाः तत्र ग्रन्थत्रयं ब्राह्मणस्य तैत्तिरीयब्राह्मणस्य। तैत्तिरीयब्राह्मणे शाखयोः वर्तते तैत्तिरीयब्राह्मणम्। पुनः मैत्रायणीसंहितायाः गद्य अंशाः मैत्रायणीयब्राह्मणं वर्तते। आरण्यकं केवलं कृष्णयजुर्वेदस्य एक एव आरण्यकं वर्तते, तैत्तिरीयारण्यकम्। उपनिषत् तैत्तिरीयारण्यकस्य अन्तिम चत्वारः भागाः उपनिषद् वर्तते। तदेव तैत्तिरीय उपनिषत्, पुनः महानारायण उत याज्ञिकी उपनिषत्। अर्थात् तैत्तिरीयसंहितायाः उपनिषद्द्वयं वर्तते, तैत्तिरीय उपनिषत्, महानारायण उत याज्ञिकी उपनिषत्। पुनः मैत्रायणीय उत मैत्री उपनिषत्, मैत्रायणीसंहितायाः। पुनः कठोपनिषत्, श्वेताश्वतरोपनिषत्, तद्वयमपि काडकसंहितायाः वर्तते। कठोपनिषत्, श्वेताश्वतरोपनिषत् च। इदानीं शुक्लयजुर्वेदस्य संहितानां विषये पठामः। शुक्लयजुर्वेदस्य केवलम् एक एव संहिता वर्तते, वाजसनेयी संहिता। वाजसनेयी संहिता तत्र तस्याः शाखाः वर्तन्ते। कण्वशाखा, माध्यन्दिनशाखा। तत्र माध्यन्दिनशाखायामेव वाजसनेयी प्रातिशाख्यसूत्रं वर्तते। तस्य कर्ता कः? कात्यायनमुनिः। पुनः शुक्लयजुर्वेदस्य ब्राह्मणग्रन्थमस्ति शतपथब्राह्मणं। तत्र 100 अध्यायाः सन्ति। शतपथब्राह्मणसम्बद्ध कल्पसूत्रं वर्तते, कात्यायनश्रौतसूत्रम् अस्ति।
शतपथब्राह्मणस्य शाखाद्वयं वर्तते काण्वशाखा माध्यन्दिनशाखा पुनः इतोपि शुक्लयजुर्वेदसम्बद्ध कल्पसूत्राणि सन्ति कस्य वाजसनेयी संहितायां कात्यायनशुल्बसूत्रं वर्तते पारस्करगृह्यसूत्रम् उत वाजसनेयगृह्यसूत्रं वर्तते वाजसनेयगृह्यसूत्रस्य अपरनाम वर्तते पारस्करगृह्यसूत्रम् इदानीं शुक्लयजुर्वेदस्य उपनिषदः इति पश्यामः। उपनिषत् शुक्लयजुर्वेदस्य बृहदारण्यकोपनिषत् पुनः ईशोपनिषत्। बृहदारण्यकोपनिषत् शतपथब्राह्मणस्य वर्तते चेत् ईशावास्योपनिषत् वाजसनेयी संहितायाम् अन्तर्भवति। इतोपि अथर्ववेदस्य विषये वक्ष्यामि। अथर्ववेदस्य अपरनाम अस्ति अथर्वाङ्गिरसवेदः। तस्य आचार्यः अस्ति ब्रह्मा। अथर्ववेदसम्बद्धकल्पसूत्राणि वर्तन्ते वैतानसूत्रं तद् गृह्यसूत्रं श्रौतसूत्रं च अन्तर्भवति तत्र। पुनः कौशिकगृह्यसूत्रम् अस्ति तत्र। अथर्ववेदसंहितायां शौनकशाखा पिप्पलादशाखा इति शाखाद्वयं वर्तते। शौनकशाखायां 30,700 मन्त्राः 6,000 पद्यानि 20 ग्रन्थाः च वर्तन्ते। शौनकशाखायाम् अथर्ववेदप्रातिशाख्यम् अन्तर्भवति। शौनकशाखा सम्बद्ध प्रातिशाख्यं वर्तते अथर्ववेदप्रातिशाख्यम्। पुनः तत्र शौनकशाखायां 6,000 सूक्तानि सन्ति खलु। तेषु 2,100 सूक्तानि ऋग्वेदात् स्वीकृतं वर्तते। पुनः अथर्ववेदस्य ब्राह्मणमस्ति गोपथब्राह्मणम्। अथर्ववेदस्य आरण्यकं नास्ति। अथर्ववेदस्य कृते आरण्यकमेव नास्ति। अथर्ववेदस्य उपनिषत्त्रयं वर्तते। प्रश्नोपनिषत्, मुण्डकोपनिषत्, माण्डूक्योपनिषत्। तत्र प्रश्नोपनिषत् पिप्पलादशाखायाम् अन्तर्भवति इति वेदानां सामान्यपरिचयः। धन्यवादः।